Muka Panchashati Padaravinda Shatakam, slokas 51 to 60. अविश्रान्तं तिष्ठन् अकृतकवचकन्दरपुटी कुटीरान्तप्रौढं नखरुचिरसटालीं प्रकटयन् प्रचण्डं कण्ठत्वं नयतु मम कामाक्षि तरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः। पुरस्तात् कामाक्षि प्रचुररसमाकण्डलपुरी पुरन्द्रीणां लास्यं तव ललितम् आलोक्य शनकैः नखश्रीभिः स्मेरा बहुवितनुते नूपुररवैः चमत्कृत्या शङ्के चरणयुगले चाटुरचनाः सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुटशशिरेखाहिमजलैः स्फुरन्ती कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्री पथिकसुदृशा पादयुगली नतानां सम्पत्तेः अनवरतम् आकर्षणजपः प्ररोहत् संसार प्रसरगरिमस्तम्भज जपः त्वदीय कामाक्षि स्मरहर मनोमोहन जपः पटीयान पायात् पदनलिनमञ्जीरनिनदः वितन्वीतानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पापरिसरं दृशानानन्द्यन्ते नलिनभवनारायणमुखाः। प्रणामोद्यद्बृन्दारक मुकुटमन्दारकलिका विलोलल्लोलम्ब प्रकरमयधूमप्रचुरिमा प्रदीप्तपादाब्ज द्युतिवितति पाटल्यनगरी कृशानो कामाक्ष मम दहतु संसारविपिनं वलक्षश्रीरुक्षाधिप शिशुसदृक्षैस्तवनकैः जिगृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षपितभवसङ्गक्षोभगरिमा वचो वै चक्षण्यं चरणयुगले पक्ष्मलयतात् समन्तात् कामाक्षि क्षतितिमिरः सन्तानसुभगान् अनन्ताभिर्भाभिः दिनमनुदिगन्तान् विरचयन् अहन्तायाहन्ता मम जडिमदन्तावलहरिः विभिन्तां सन्तापं तव चरणचिन्तामणिरसौ ददानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधर महिषि कामाक्षि भजतां तमकेतुर्मातः तव चरणपद्मो विजयते। नयन्तीं दासत्वं नलिनभवमुख्यान् असुलभ प्रदानाधीनानाम् अमरतरुदौर्भाग्यजननी जगज्जन्मक्षेम क्षयविदुषु कामाक्षि पदयोः धुरीणामिष्टे कः तव भणितुम् आहो पुरुषिकाम्।